ॐ श्री गणेशाय नमः। अथ श्री मोहिनीराजध्यानम्। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर् भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पल कैरवाम्बुजदलन माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरति पुण्ड्रेक्षुदण्डोद्भवं सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवौकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं। सूर्याद्युतां गद्युतिं दिव्यां भूषणभूषितां वर्करां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। भर्गे भानि भवानि भक्तिसुरभिर भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पलकैरवाम्बुजदलन माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरति पुण्ड्रेक्षुदण्डोद्भवं सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीन्द्रसिंहं भजे। असतविषमघ्निं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं। भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं। शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतिं दिव्यां भूषणभूषितां वर्करां पीताम्बरीं सुन्दरीं। पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिं च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। भर्गे भानि भवानि भक्तिसुरभिर् भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पलकैरवाम्बुजदलन् माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरतीं पुण्ड्रेक्षुदण्डोद्भवां सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीन्द्रसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीमालसां शाम्भवीं। भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं। शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवास नाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां। श्री इष्टदान्युत्सुकां उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटां शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। भर्गे भानि भवानि भक्तिसुरभिर भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पलकैरवाम्बुजदलन् माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरतीं पुण्ड्रेक्षुदण्डोद्भवां सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं। भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं। शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रियं मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवांस्दिवोकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां। ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटां शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। भर्गे भानि भवानि भक्तिसुरभिर्भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पलकैरवाम्बुजदलन् माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरतीं पुण्ड्रेक्षुदण्डोद्भवां सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विशिष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं। भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं। शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवास नाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं। हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। भर्गे भानि भवानि भक्तिसुरभिर भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पल कैरवाम्बुजदलन माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरति पुण्ड्रेक्षुदण्डोद्भवं। सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृतां अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं। भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं। शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवांस्दिवौकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके फर्गे भानि भवानि भक्तिसुरभिर भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पल कैरवाम्बुजदलन माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरति पुण्ड्रेक्षुदण्डोद्भवं सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं। भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं। शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटां शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे। महालये मान्त्रके फर्गे भानि भवानि भक्तिसुरभिर भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पल कैरवाम्बुजदलन माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरति पुण्ड्रेक्षुदण्डोद्भवं सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीन्द्रसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रियं मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवास नाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकां उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटां शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके फर्गे भानि भवानि भक्तिसुरभिर भाग्ये कलब्धे भये। वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं। कलहारोत्पल कैरवाम्बुजदलन माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरति पुण्ड्रेक्षुदण्डोद्भवं। सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं। सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं। भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं। शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रियं मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवास नाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं। पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकां। उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां। भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटां शङ्खचक्रमसिं च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। फरगे भानि भवानि भक्तिसुरभिर भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं। कलहारोत्पल कैरवाम्बुजदलन। माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरति पुण्ड्रेक्षुदण्डोद्भवं सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रियं मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवास नाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकां उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटां शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। भर्गे भानि भवानि भक्तिसुरभिर भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पलकैरवाम्बुजदलन् माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरति पुण्ड्रेक्षुदण्डोद्भवं। सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विशिष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रियं मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवास नाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटां शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। भर्गे भानि भवानि भक्तिसुरभिर्भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पलकैरवाम्बुजदलन् माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरतीं पुण्ड्रेक्षुदण्डोद्भवां सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां। चन्द्रार्धचूडां भजे। लक्ष्मी शोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्यां भूषणभूषितां वरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यतभानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरैः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटां शङ्खचक्रमसिं च राहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले माया मोहिनि मङ्गले मधुहरे महालये मान्त्रके। भर्गे भानि भवानि भक्तिसुरभिर् भाग्ये कलब्धे भये वन्दे विश्वस्रजे विघन्तु दहरे वन्दे विधे वैष्णवीं। कलहारोत्पलकैरवाम्बुजदलन् माकन्दसन मञ्जरी कान्दण्डं करपङ्कजेन पधरतीं पुण्ड्रेक्षुदण्डोद्भवां सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजनसन्निभां त्रिनयनां चन्द्रार्धचूडां भजे। लक्ष्मी शोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजे। असतविषमघ्नीं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासि यत्सिन्धुमभ्यां कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपवस्रमाणां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिः करैः बिभ्राणामसि पात्रशूलडमरून् श्रीम्रालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिनपादुकां प्रणततां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते ककुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रियं मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोर पराक्रमे निवारये महादुःख पाहि मां करुणेश्वरी। क्षेत्रं वै निधिवास नाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवान् दिवाकहिते लोकैः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे मालसा विभूषणयुता तस्मै नमो वैष्णवे।